ओम यो वेदादवसरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः। आरप्स्यताम्। ओम श्री गुरुभ्यो नमः। श्री भवानी शंकराय नमः। श्री मात्रे नमः। अद्यतनशिबिरस्य प्रारम्भम् अस्माकं सभाप्रारम्भप्रार्थनया कुर्मः। इदानीं दीपप्रज्वलनार्थम् अहम् अधुना परमपूज्यगुरुवर्यं प्रार्थयामि। गुरुवर्याणां सह धर्मप्रचारक वैद्य श्री चैतन्य गुल्वाडी महोदयम्, अस्माकं चित्रापुरमठस्य प्रबन्धकः श्री किशोर कुम्बळे महोदयम्, अनन्तरं गीर्वाण प्रतिष्ठायाः पूर्व अध्यक्षा सुजाता हल्दीपुर महोदयाम्, अपि तु वैद्या श्रीमती तिर्कर्नाड वृंदा महोदयाम् अपि आह्वयामि। इदानीं सर्वे दीपो हरतु मे ध्वान्तं संविद्दीपनमोऽस्तुते। ओम अग्निनाग्निसवेद्यते कविर्भवान्त्रिर्वा भव्यवाड्यूहास्यः जातवेदसे सुनवामसो ममराति यतो निदाहाति वेदाः सनः पर्षदपि दुर्गाणि विश्वानावेव सिन्धुं दुरिताग्निः। ओम दीर्घतमामामतेयो दुर्वान्दशमे युगे अपार्थैः यतीनां ब्रह्मा भवति सारथिः। सर्वणान प्रजया धनेन त्यागेनैके अमृतत्वमानुषुः परेण नागं निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगादते शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे रम्यपापं परमेश्वरभूतयत्पुण्डलीकं पुरमध्ये सद्ग्रस्तं तत्रापि दर्हं गगनं विशोकस्तस्मिन् निरन्तस्तदुपासितव्यं यो वेदादवसरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः। इदानीं गीर्वाण प्रतिष्ठा प्रार्थना कर्तुं शिल्पा पाचिम् आह्वयामि।
जयति जयति गीर्वाणी सरस्वती सुरसवती जयति जयति गीर्वाणी सरस्वती सुरसवती सारस्वत जनमोहिनी संस्कृत सुविलासिनी सारस्वत जनमोहिनी संस्कृत सुविलासिनी परा पश्यन्ति रूपिणी मध्यमा सावैखरी परा पश्यन्ति रूपिणी मध्यमा सावैखरी व्यञ्जन स्वररञ्जनी अक्षमाला विमर्शिनी व्यञ्जन स्वररञ्जनी अक्षमाला विमर्शिनी जयति जयति गीर्वाणी सरस्वती सुरसवती सारस्वत जनमोहिनी संस्कृत सुविलासिनी वाक्शास्त्रनिवासिनी ज्ञानमोक्षप्रदायिनी वाक्शास्त्रनिवासिनी ज्ञानमोक्षप्रदायिनी ज्ञानप्रिय आराध्य देवी सारस्वत जनस्वामिनी ज्ञानप्रिय आराध्य देवी सारस्वत जनस्वामिनी जयति जयति गीर्वाणी सरस्वती सुरसवती सारस्वत जनमोहिनी संस्कृत सुविलासिनी संस्कृत सुविलासिनी संस्कृत सुविलासिनी। धन्यवादः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। प्रप्रथमं गुरुचरणयोः वन्दनं करोमि। अस्माकम् अहोभाग्यं यत् गुरुवर्याणाम् उपस्थितिः अत्र अस्ति। आशीर्वचनार्थम् इदानीम् अहं प्रार्थये। आनन्दाश्रमशिष्याग्र्यं स्वानन्दाम्बुधिमज्जितम् आनन्दाश्रमिणं वन्दे परिज्ञानाश्रमं गुरुम्। ओं श्रीगुरुभ्यो नमः। श्रीभवानी शंकराय नमः। श्रीमात्रे नमः। मस्त खुशीचं तसं तुमकां सगळ्यांक हांगा पळोवन तदपि अस्मिन् दिने अस्य समाजस्य ये वरिष्ठाः ज्येष्ठाः आसन् एकस्मिन् समये भीताः ते शिव शरणं गताः। कुत्र? महाबलेश्वरस्य गोकर्णे गोकर्णप्रान्तस्थिते। किमर्थम्? यूयम् अब्राह्मणाः इति घोषितमासीत्। तैः प्रतिस्पर्धिभिः राज्ञापि तथैव आज्ञा प्रायः दत्ता। अन्यथा भवतां गुरुः कः, मठः कः इति स्थापयतु इति आदेशः, राज्ञादेशः, आदेशः आगतः। किन्तु तेषां निष्ठा
शिवसमर्पणय बुद्ध्या यद् तैः आचरितं तस्मादेव प्रथमगुरुवर्याः प्राप्ताः समाजेन। वस्तु तत्तु न नूतनं, समाजेन समाजस्य सदस्यैः विस्मृतमासीत्। परम्परया गुरुपरम्परया अनुगृहीतः समाजः येन केनापि कारणेन स्यात् विस्मरणम् अभवत्। आपत्कालीनस्थितौ पुनः स्मरणम् अभवत्। किन्तु तैः ज्ञातं वस्तुतः किम् आसीत्, कीदृशी अवस्था आसीत् गुरुप्राप्तेः पूर्वमेव किञ्चित् प्राग्। समृद्धः समाजः, प्रतिष्ठितः समाजः। मठस्य गुरोः आवश्यकता नैव अनुभूता तैः। श्रेयो मार्गः विस्मृतः, सांसारिक यद् समृद्धिः प्राप्ता तेनैव सन्तुष्टाः। तेषां जीवनं किम् अग्रं गच्छन् आसीत्। किन्तु तद् यदा आलोचना कृता सर्वम् अस्माकं लुप्तं भवेदिति भीत्या ते गतवन्तः तत्र। सत्यं किल? अस्मिन् अद्यतनपरिस्थितिः एव भिन्ना। वयं सर्वे समानाः। किं ब्राह्मणत्वं, ब्राह्मण नाम किम् इति उच्यन्ति जनाः। किन्तु तस्मिन् काले अब्राह्मणः कश्चित् घोषितश्चेत् तस्य सम्पत्तिः गतः एव इति मन्ये। प्रायः सर्वं नष्टमेव जातं। तस्मात् तस्मिन् परिस्थितौ किन्तु तत्तु हीनभावनया नैव पश्यामः। गीतायाम् उक्तं किल, आर्तो जिज्ञासुरर्थार्थी ज्ञानी च चतुर्भिः अहं पूज्यः वरेण्यः। ते मम भजनं कुर्वन्ति इति आर्तः स्यात्। किन्तु तदा पुनः सम्बन्धः स्थापितः परम्परया सह। अद्य वयं तत्र गताः। किमर्थं? तादृशं विस्मरणं कदापि न भूयात् इति अग्रे। सत्यम् आशीर्वचनात्मक नहीं है कदापि नैव तथा भवितुम् अर्हति। न वयं विस्मरामः, न अग्र ये सदस्याः समाजस्य युवा पीढ़ी तैः अपि कदापि न विस्मर्तव्यम् इति प्रतिज्ञां कृत्वा वयं तत्र गतवन्तः किल। अन्यच्च अस्माकमेव कृतज्ञतामपि अर्पयितुं प्रायः अहं गच्छामि। अस्मिन् सन्दर्भे भवन्तः अपि आगतवन्तः, महान् सन्तोषः। किमर्थं? यतोहि सा एव प्रतिज्ञा कथं वा प्रकटितव्यम् अस्माभिः सारस्वतैः। अस्माकमेव स्तरवर्धनं करणीयम् इति निश्चित्य शिबिरम् इदम् आयोजितं वर्तते। प्रकटतया भवतां निष्ठा भक्ति अत्र प्रसारिता। तस्मात् सन्तोषः। अनुग्रहं स्वीकृत्य वयमत्र आगतवन्तः पुनः। सत्यं किल? स्तरवर्धनं कस्य स्तरं? प्रत्येकस्य जीवस्य स्तरं तत्र वर्धनम् अपेक्षितम्। या तपस्या अपेक्षिता अस्य स्तरवर्धनस्य कार्यक्रमे सा तस्य विनियोगः वयम् अस्माकम् आध्यात्मिके एव कुर्मः। सत्यं किल? अन्यत् किमपि प्रयोजनमेव नास्ति। गुरुवर्यैः उक्तम् अधुना प्रचलति अस्माकं समाजे, किन्तु न वयं सन्तुष्टाः। इतोपि अधिकम् अस्माभिः ज्ञातव्यं, सौष्ठव्यं, भाषायाः प्रयोगे आनीतव्यम् इति सङ्कल्प्य स्तरवर्धनार्थं सज्जाः वयं सर्वे। तस्मात् महान् सन्तोषः। केवलं पूजादिकं कृत्वा आगत्य पुनः विस्मरणं भवेत् न मास्तु। पुनरागत्य पीठे तस्य प्रतिज्ञायाः क्रियान्वयं वयं
कुर्वन्तः सन्ति। कृतप्रत्ययस्य अधुना प्रथमकल् अध्यापनम् अध्ययनं चिन्तनं भविष्यति किल। उत्सुकतया अहमपि श्रोतुम् इच्छामि। सांगले आतां मेळता की तशी दवरले अरे तोंड तू मागीर गो गोडावंत तूं बसले अरे मामान सूर करना पळया तेका एक चिके कलर आसता जार आमी घोट गिळतो बस का एक प्लास्टीक आनी खंयचे हातावड जायना हय कलर्ड आशिल्लें पण सूर जावन पयलीं खाली जालें। तादृशः मनसि यस्य विचारः बुद्धि जागरिता तादृशाः सदस्याः यस्य समाजे वर्तन्ते तत् समाजस्य स्तरवर्धनं तु निश्चितमेव किल। स्तरवर्धनार्थं कीदृशाः नियमाः द्वित्राः नियमाः अपि स्वीकर्तव्या। प्रकरणं कल्ले महोदयेन कल्ले वाट् इस् देट् विषयः कृतप्रत्ययस्य विषयाः तस्य चिन्तनं भविष्यति अत किल। किन्तु वैयक्तिकरूपेण भवद्भिः अपि द्वित्राः सङ्कल्पाः यदि स्वीकृतः तर्हि वस्तुतः स्तरवर्धनं भविष्यति। प्रार्थना गीर्वाणप्रतिष्ठायाः प्रार्थना उच्चारणसमये कतिपयः पठित्वा उच्चारणं कृतवन्तः केचनस्तु स्मरणं कृत्वा तस्य उच्चारणं कृतवन्तः महान् सन्तोषः तदपि स्तरवर्धनम्। अन्यच्च यथा अहं प्रयत्नं कुर्वन् अस्मि तथैव भवद्भिः अपि भाषणे इदमपि यदा समक्षम् अस्ति तर्हि अपठित्वा एव वक्तुं प्रयत्नं करणीयं। पठित्वा कोऽपि वदेत् केन लिखितं न जानीमः। सो स्टार्ट दैट एक धैर्य कराते प्रिपेयर मेमोराइज और वॉट एवर दैट विल बी वेरी गुड। अनाउंसमेंट्स and kartana or when you introduce or wherever advantage the jasta why ke na you'll be brief also. I am happy now the labored so fringe benefit म्हणून येता सो तशी एक थोडे संकल्प घे आती इट विल बी वेरी नाइस एटलीस्ट हांग करतना। ओम श्री गुरुभ्यो नमः। श्री भवानी शंकराय नमः। श्री मात्रे नमः। सर्वेभ्यः जय शंकर। एकः राजनीतिज्ञः आसीत्। राजनीतिज्ञः इत्युक्ते पॉलिटिशियन्। राजनीतिज्ञाः तेषां भाषणं कथं प्रारम्भं कुर्वन्ति भाइयों और बहनों। कश्चित् राजनीतिज्ञः आसीत् किल सः भिन्नः आसीत्। सः कथं वदति भाइयों और एक को छोड़कर मेरे बहनों। तथैव अहमपि भ्रातरः तथा एकां विहाय मम भगिन्यः इति उक्त्वा मम भाषणं प्रारम्भं करोमि। सर्वेभ्यः पुनः स्वागतम्। अद्य केचन अंशाः सन्ति प्रथमत्वेन फस्ट्। अद्य अस्माकं सत्रस्य प्रथमं दिनम्। एषः वर्गः प्रथमः वर्गः। एतस्मिन् पुण्यक्षेत्रे गुरुवर्याणां दिव्यसान्निध्ये शिराले मठे मम प्रथमः वर्गः। इतः पूर्वमपि स्तरवर्गान् चालितवान्
परन्तु ते सर्वे अन्तर्जालमाध्यमेन आसन्। अद्य प्रथम वर्गः अहं प्रत्यक्षरूपेण कुर्वन् अस्मि। अनन्तरम् अन्येकः अंशः, इतः पूर्वं मम स्तरवर्धनवर्गे केवल बेङ्गळूरुस्थाः अध्यापिकाः आसन्। अद्य सर्वाः अध्यापिकाः अत्र सन्ति इति महान् सन्तोषस्य विषयः। विषयं तु सर्वे जानन्ति। केचन कृत्प्रत्ययाः। विषयस्य पूर्वं एकम् अस्वीकरणम् अस्ति। अस्वीकरणम् इत्युक्ते आङ्ग्लभाषया डिस्क्लैमर्। किम् अस्वीकरणम् इति पश्यन्तु। सूत्रं सर्वाणि अहं न जानामि, भाष्यमपि न जानामि। यदहम् इच्छामि तत्तु अन्तिमपङ्क्त्याम् अस्ति। सर्वे शृण्वन्तु, प्रसन्नाः भवन्तु, सा मम इच्छा अस्ति। सर्वे प्रसन्नाः भवन्तु इति मम आशयः। अस्तु, प्रारम्भं कुर्मः। प्रत्ययः, कृत् प्रत्ययः इति उक्तवान्। तत्पूर्वं प्रत्ययः इत्युक्ते किम् इति पश्यामः। प्रत्ययः इत्युक्ते आङ्ग्लभाषया सफिक्स् इति वदन्ति। प्रातिपदिकेन सह वा धातुभिः सह, धातुना सह वा योजयितुं शक्नुमः। तत् कृत् प्रत्ययः इति, प्रत्ययः इति वदन्ति। प्रत्ययानाम् आवश्यकता अस्ति वा? प्रत्ययानाम् आवश्यकता बहु अस्ति। किमर्थम् इत्युक्ते प्रत्ययानां विना, प्रत्ययान् विना संस्कृतभाषा एव नास्ति। संवहने किम् आवश्यकं? वाक्यानि आवश्यकानि। वाक्यम् इत्युक्ते अर्थपूर्णपदानां समूहः। तर्हि पदम् इत्युक्ते किम्? पदम् इत्युक्ते सुबन्तं वा तिङन्तं, सुप्तिङन्तं पदम् इति वदन्ति। सुबन्तं भवेत् वा तिङन्तं भवेत्। सुबन्तं भवेत् चेत् सुप्रत्ययस्य आवश्यकता अस्ति। तिङन्तं भवेत् चेत् तिङन्तप्रत्ययस्य आवश्यकता अस्ति। अतः प्रत्ययानाम् आवश्यकता अस्ति एव। प्रत्ययं प्रकृत्या सह युज्यते। प्रकृतिः इत्युक्ते मूलरूपं। मृत्तिका अस्ति, परन्तु अस्मभ्यः घटस्य आवश्यकता अस्ति। तर्हि वयं कुम्भकारस्य समीपं गत्वा घटं क्रीणीमः। मृत्तिकातः घटस्य रूपम् अभवत्। मृत्तिका मूलरूपम् अस्ति, घटः अन्तिमरूपम् अस्ति। तथैव सुवर्णमपि, सुवर्णम् अस्ति, हारस्य आवश्यकता अस्ति चेत् वयं स्वर्णकारस्य समीपं गत्वा हारं क्रीणीमः। अतः सुवर्णं मूलरूपं अस्ति, हारः अन्तिमरूपं। तथैव प्रकृतिः प्लस् प्रत्ययः इति पदं भवति। प्रकृति इत्युक्ते मूलरूपं, रूट्। नामपदस्य प्रातिपदिकं भवति मूलरूपं। क्रियापदस्य मूलरूपं धातुः भवति। प्रातिपदिकं प्लस् प्रत्ययः नामपदं भवति। क्रियापदस्य मूलरूपं धातुः प्लस् प्रत्ययः क्रियापदं भवति। एतत्तु मूलविषयः। कति विधाः प्रत्ययानि सन्ति इति पश्यामः। तत्पूर्वम् उदाहरणं पश्यामः। रामा रीड्स् इति वाक्यमस्ति। राम इत्युक्ते मूलरूपं,
पठ् इत्युक्ते तदपि मूलरूपं बट् रामपठ् इत्युक्ते अर्थपूर्णं भवति वा न भवति अतः रामस्य राम इति शब्दस्य रामः कर्तुं रामः पठति इति अर्थपूर्णं वाक्यं भवति राम प्लस् सुप्रत्यय योजयित्वा रामः इति भवति सु इति सुप्रत्ययस्य नाम रामः राम प्लस् सु योजयामः चेत् एव रामः भवति नो चेत् राम इति एव भवति राम इत्युक्ते किमपि अर्थं नास्ति अतः रामस्य रामः इति कर्तुं रामः रामं रामान् किमपि कर्तुं सुप्रत्ययानाम् आवश्यकता अस्ति एव इदानीं क्रियापदं स्वीकुर्मः पठति इति अस्ति तस्मिन् कति प्रत्ययाः सन्ति धातुः प्लस् प्रत्ययः द्वौ प्रत्ययौ स्तः पठ् इति धातु अ इति एकः प्रत्ययः ति इति एकः प्रत्ययः पठ् इति धातुः अ इत्युक्ते विकरणप्रत्ययः ति इति तिङ् प्रत्ययः अत्र द्वौ प्रत्ययौ स्तः पठ् इति धातुं पठति इति कर्तुम् आवश्यकता द्वौ प्रत्ययानाम् प्रत्ययोः आवश्यकता अस्ति तर्हि कति विधाः प्रत्ययाः सन्ति इति पश्यामः प्रत्ययाः सप्तविधाः सन्ति सनादिप्रत्ययः विकरणप्रत्ययः कृत्प्रत्ययः तिङ् प्रत्ययः सुप्रत्ययः स्ति प्रत्ययः तथा तद्धितप्रत्ययः विकरणप्रत्ययः कृत्प्रत्ययः तथा तिङ् प्रत्ययः धातुभिः सह युज्यन्ते सुप् स्त्री तथा तद्धितप्रत्ययाः प्रातिपदिकैः सह युज्यन्ते कृत्प्रत्ययं प्रातिपदिकेन सह योजितुं न शक्यते तथैव धातुभिः सह सुप्रत्ययनं योजनं न भवति परन्तु सनादिप्रत्ययाः सन्ति ते धातुभिः सह अपि योजयितुं शक्नुमः प्रातिपदिकैः सह अपि योजयितुं शक्नुमः अत्र सप्तविधासु प्रत्ययाः सन्ति सप्तविधाः प्रत्ययाः सन्ति तेषु वयं कृत्प्रत्ययानां विषये केचन प्रत्ययान् स्वीकृत्य एव विषयं जानीमः केषु कृत्प्रत्ययेषु अप्राक्सिमेट्लि 140 अस्ति अतः सर्वेषां विषये वक्तुं न शक्नुमः एकं वा द्वे प्रत्ययं स्वीकृत्य एव विषयं चर्चां कुर्मः अद्य प्रथमप्रत्ययः तृच् प्रत्ययः अस्ति तृच् प्रत्ययः एकः कृदन्तप्रत्ययेषु एकः प्रत्ययः अस्ति कृत्प्रत्ययः अतः धातुना सह एव योजयितुं शक्नुमः धातु प्लस् तृच् प्रत्ययः तत्र किं भवति चकारस्य अन्तिमचकारस्य लोपः भवति अतः तृ इति एव अवशिष्यते चकारस्य लोपः भवति अतः दा प्लस् तृ एव अवशिष्यते सो दातृ इति प्रातिपदिकं लभ्यते कृत्प्रत्ययस्य योजनेन धातूना सह कृत्प्रत्ययं योजयित्वा वयं प्रातिपदिकं लभामः धातुः दातृ बिकम्स् दि प्रातिपदिक त्रिषु लिङ्गेषु अपि योजयितुं शक्नुमः पुल्लिङ्गे दाता इति भवति दात्री इति स्त्रीलिङ्गे भवति नपुंसकलिङ्गे दातृ इति भवति त्रिषु लिङ्गेषु अपि योजयितुं शक्नुमः प्रयोजनं कर्तुं शक्नुमः सर्वेषु स्थलेषु
चकारस्य लोपः एव भवति, तत्र अपवादः नास्ति, तृ एव अवशिष्यते। दातृ इज द प्रातिपदिक, पुल्लिंगे दाता, स्त्रीलिंगे दात्री, नपुंसकलिंगे दातृ इति भवति। कोऽपि सन्देहः अस्ति वा? एषः प्रत्ययः कर्तृर्थे योजयामः। नुल् तृचौ इति अस्ति, बोत् आर् इण्डिकेटिङ्ग् द डोर् आफ् द आक्षन्। कर्ता कः इति सूचयति एषः प्रत्ययः। कोऽपि क्रियायाः वदतु वदतु। योजयितुं शक्नुमः। ददामि अस्ति, उदाहरणानि सन्ति। यः पचति सः पक्ता भवति, या पचति सा पक्त्री भवति। पुल्लिङ्गे पक्ता, पच् धातोः तृ प्रत्ययं योजयित्वा पक्ता इति भवति। स्त्रीलिङ्गे पक्त्री इति भवति। पक्तृ इति प्रातिपदिकम्, अतः पक्ता इति पुल्लिङ्गे, पक्त्री इति स्त्रीलिङ्गे। तथैव यः जानाति सः ज्ञाता, या जानाति सा ज्ञात्री। तो धातुना सह तृच् प्रत्ययम् उपयुज्य प्रातिपदिकं प्राप्यते। अस्मिन् पृष्ठे धातुना सह तृच् प्रत्ययम् उपयुज्य प्रातिपदिकं प्राप्यते इति वाक्यम् अत्र किमर्थं दृश्यते? वयं धातुम् उपयुज्य प्रातिपदिकं लभामः इति। किन्तु प्रातिपदिकादनन्तरम् अधुना यत् दृश्यते तद् पक्ता इति पुनः प्रातिपदिकान्ते ते सूचना आदौ आगन्तव्यम् अथवा अत्र तस्मिन् सन्दर्भे तस्य अप्रासङ्गिकम्। अस्तु, धन्यवादः। प्रथम अर्लियर् नहीं अर्लियर स्लाइड इट शुड हैव कम इन। अस्तु, यू हैव क्रॉस्ड दैट प्रातिपदिकम्। अर्थवद धातुर प्रत्ययः प्रातिपदिकं स्यात्। अर्थवद अधातु अप्रत्ययः प्रातिपदिकं स्यात्। प्रातिपदिकं वाज अर्लियर। खंच एग्जांपल अशिल्लें धातृ it goes to dhata, it is a padam. A padam ma prayogita. Dhata is and the pakta is already a dhata. So we have gone to already beyond pratipadikam. So this line should come in the time. Don't feel bad. I'm not understand. तरी अत्र पक्ता पक्तृ भवति। पक्त्री इति पक्तृ इति प्रातिपदिकं भवति। पक्ता इति वाक्यं प्रथमा विभक्त्याम् अस्ति। अत्र तु पक्ता एव तत्तु शब्दः पदम् इति पदान्तं वर्तते किल, तस्मात् पक्ता इति शब्दस्य प्रयोगः कर्तव्यः। पदान्तं तत् स अन्तं पदं यत् तदेव प्रयुञ्जीत। So we can use pakta. जो पहले धातु और एक प्रत्यय लागेगा that is not a padam. So this line should appeal to that. Then it is a pratipadika. You can understand. Here we are already on pakta, paktri, jnata, jnatri. We have crossed that padam. The pratipadika was intermediate stage. अत्र धातोः योजनसमये तृच् प्रत्ययस्य योजनसमये कानि परिवर्तनानि भवन्ति इति दर्शितमस्ति। धातोः अन्तिमः वर्णः इकारः वा दीर्घ इकारः अस्ति चेत् ए इति परिवर्तते। उ अथवा ऊकारस्य ओ इति, ऋकारस्य अर् भवति। च वा जकारः अस्ति चेत् क भवति। दकारस्य तकारः इति दर्शितमस्ति।
उदाहरणानि अपि पश्यामः. I think you should make notes later. Current night, you are stopping the flow. एकदम उदाहरण मेरे आप बसतला. You may have to come back to this slide. ऐसा बरों gets not in the Next slide also it is shown, so you can relate to that. No problem. I want उदाहरण. हाँ. नी इति धातु अस्ति. प्रत्ययं योजयामः चेत् नी इति न प्लस ई प्लस तृच्. अन्तिमवर्णः ई अस्ति. ईकारः अस्ति. तस्य ए इति परिवर्तनं भवति. न प्लस ए प्लस तृच्. नेत्र इति प्रातिपदिकं लभ्यते. ईकारस्य एकारः भवति. नेत्र इति अभवत्. नेत्र इति प्रातिपदिकं नेता नेत्री नेत्र इति त्रिशिलिङ्गेषु भवति. तथैव ऋकारस्य अन्तिमवर्णः ऋ स्वरः. तस्य क प्लस ऋ इति क प्लस अर् भवति. कर् इति भवति. कर् प्लस तृच्. कर्तृ इति भवति. कर्तृ इति प्रातिपदिकं. कर्ता कर्त्री कर्तृ इति प्रथमाविभक्त्यां भवति. पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गेषु. ईकारस्य तथा ऋ स्वरस्य ऋकारस्य परिवर्तनं कथं भवति इति अत्र अस्ति. अत्र गम् इति धातु मकारस्य गन् नकारे परिवर्तनं भवति. अतः गन् प्लस तृच् गन्तृ इति प्रातिपदिकं लभ्यते. तस्य गन्ता गन्त्री वा गन्तृ इति नपुंसकलिङ्गे त्रिशिलिङ्गेषु भवति. अन्येकम् उदाहरणं पच् इति धातु चकारस्य ककारे परिवर्तनं भवति. पक् प्लस तृ इति भवति. पक्तृ इति प्रातिपदिकं लभ्यते. पक्ता पक्त्री पक्तृ इति पुल्लिङ्ग स्त्रीलिङ्गे तथा नपुंसकलिङ्गे. हाँ पक्त पक्तृणी पक्तॄणि इति. इदानीम् उपधावर्णः. उपधावर्णे कानि परिवर्तनानि भवन्ति. उपधा इत्युक्ते पेनल्टिमेट् लेटर्. धातोः उपधावर्णे कानि परिवर्तनानि भवन्ति इति दर्शितमस्ति. ईकारः एकारः ह्रस्व ईकारः एव. अर्लियर् इकार दीर्घः अपि आसीत्. अत्र ह्रस्वः एव. उपधावर्णे ह्रस्व ईकारस्य वा ह्रस्व उकारस्य एव परिवर्तनं भवति. ऋकारः तु अस्ति एव. सेट् धातुः अस्ति चेत् ईकारस्य इडागमः अपि भवति. पुनः उदाहरणानि पश्यामः. लिख् इति धातुः अस्ति. तत्र ल प्लस ई प्लस ख प्लस तृच् इकारः उपधावर्णः भवति. अतः इकारस्य एकारे परिवर्तनं भवति. ल प्लस ए भवति. ख प्लस तृ लेख् तृ. सेट् धातुः अस्ति चेत् इकारः भवति. इडागमः भवति. अतः लेखितृ इति भवति. लिख् धातोः तृच् प्रत्यययोजनेन लेखितृ इति प्रातिपदिकं भवति. लेखिता लेखित्री लेखितृ अपि स्त्रीलिङ्गे पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे. इकारस्य एकारे परिवर्तनम्. अत्र उकारस्य चुर् धातुः उकारस्य ओकारे परिवर्तनं भवति. अत्र चोर् प्लस तृच् प्रत्ययः भवति. चोर इत्र इति भवति. अतः विकरणप्रत्ययः अपि भवति. अत्र अय इति विकरणप्रत्ययः. चोर इत्र इति प्रातिपदिकं भवति. चोरयिता चोरयित्री चोरयितृ. उकारस्य ओकारस्य परिवर्तन विषये उदाहरणम्.
किम् अन्य एकं प्रातिपदिकं भवान् उक्तवान् तत् किम् आसीत् कडेच यितृ कस्य नपुंसकलिङ्गं नव्हतं नपुंसकलिङ्ग च चू च चोदल देन् ही कस्य अय इति विकरणप्रत्ययः दशमगणधातुः किल नीच् निच् प्रत्ययः न अनिचे अपि अस्ति किल दशमगणस्य निच् न भवति चेत् दशमगणस्य तथैव ख इति खी कथं भवति इडागमः भवति सेट् धातुः अस्ति चेत् इडागमः भवति अधुना ऋकारस्य नृत् प्लस् तृच् न प्लस् ऋ प्लस् तृ ऋकारकारस्य अर् इति भवति नर् नर्तितृ नर्तितृ पुनः इडागमः भवति नर्तितृ इति भवति सारी नर्तितृ इति भवति इडागमः भवति नर्तितृ इति भवति प्रातिपदिकं लभ्यते नर्तिता नर्तित्री नर्तितृ इति तस्य इदानीं प्रश्नानां समयः See the last slide, the earlier slide. एतस्य नृत्यस्य नर्तिता अस्ति पुरुषोत्तमः एतस्य नृत्यस्य नर्तिता अस्ति पुरुषोत्तमः पुल्लिङ्गं नर्तिता इति पुल्लिङ्गे पुल्लिङ्ग तदेव संशयः आसीत् किल संशय खल्लक्षिण तदपि भवति उदाहरणमस्ति दर्शयामि नर्तिता इति पुल्लिङ्ग पश्यामः तदपि अस्ति भुज् प्लस् तृ एकैकशः वदतु सर्वे वदन्तु भू इति भो भवति अनन्तरं ज भो क भवति तृ च गच्छति तर्हि भोक्तृ तो भोक्ता भोक्त्री भोक्तृ उत्तमम् वदतु स्वीकरोतु वदतु छिद् इकार एकार भवति छे भवति दकार तकार भवति तदनन्तरं त्रच च गच्छति क्षेत्र भवति अस्तु उत्तमं क्षेत्र चेता चेता इति भवति चेता त्यज क्षेत्रीय क्षेत्र चेता भवति चेता क्षेत्री क्षेत्र व्यञ्जनं तस्य परिवर्तनं भूत्वा क भवति तर्हि त्यक्तृ एवं भवति त्यक्ता त्यक्त्री त्यक्तृ वदतु वदतु सरला अस्ति अति सरला अस्ति पात्र एव पात्र पाता पाता पात्री पात्र
सेट् धातुः अस्ति इडागमेन पठितृ पठिता त्रिषु लिङ्गेषु पठिता पठित्री पठितृ चलितृ सो चलिता चलित्री चलितृ रक्षिता रक्षितृ भवति तदा रक्षिता रक्षित्री तरितृ भवति तरिता तरिता तरित्री तरित्र अर् भवति किल ऋकारस्य तर् भवति किल ऋकारस्य अर् भवति तर् थ प्लस् अर् भवति तर् भवति इडागमः अस्ति तरित्र भवति भेतृ क्रेतृ ईकारः अस्ति चेत् ईकारः भवति क्रेतृ इति भवति क्रेता क्रेता क्रेतृ क्रेतृ हर्तृ हर्ता हर्ता हर्त्री हर्तृ नन्तृ नन्ता अनन्तृ हन्तृ हन्ता हन्त्री हन्तृ श्रोतृ श्रोता श्रोता श्रोत्री श्रोतृ दाता व्यस्मि वक्तृ वक्ता वक्त्री वक्तृ इदानीं तृच् प्रयोगस्य प्रयोगं भवति रामः रावणं हन्ति इति अस्ति कृत् प्रत्ययं योजयित्वा रामः रावणस्य हन्ता हन्ता अस्ति अस्ति इति प्रत्याहारः अध्याहारः रामः रावणस्य हन्ता हन्ता इति तृच् प्रत्ययस्य प्रयोजनम् क्रेत्री फलानां क्रेत्री गन्तृ मित्रं विद्यालयस्य गन्तृ नपुंसकलिङ्गे अस्ति अतः गन्त्र मित्रम् इति नपुंसकलिङ्गं विद्यालयस्य षष्ठी विभक्ति भवति द्वितीया विभक्तिः अस्ति प्रथमवाक्ये तस्मिन् ते तत् षष्ठी विभक्ते परिवर्तनं विभक्त्यां परिवर्तनं भवति दाता धनिकः धनस्य दाता तालिका देवस्य नन्त्री श्रोता बालकः गीतस्य श्रोता
चित्रस्य द्रष्टा समद्रष्टा निश्चयैव समद्रष्टा इति अस्ति किल निर्माता निर्माता द्रस्य निर्माता धनस्य अपहर्ता देशरक्षिता देशरक्षिता देशं रक्षति इति देशरक्षिता वादयिता वेणुवादयिता आनन्ददाता अन्नदाता अन्नं ददाति चेत् अन्नदाता गणनेता तृच् प्रत्यय तृच् प्रत्ययः पालयिता धर्मपालयिता लेखित्री स्त्रीलिङ्गः अस्ति किल कथालेखित्री तृष्प्रत्ययस्य विषयः अभवत् इदानीम् अन्येकः प्रत्ययस्य परिचयं कुर्मः अत्र पावकः हारकाः हारकः इति शब्दाः सन्ति ते कथम् आगताः इति पश्यामः हारकः इति कथम् अभवत् पावकः इति कथम् अभवत् तस्य एतस्य शब्दस्य एव न अनेक उदाहरणेन पश्यामः नुल् प्रत्यय तृच् प्रत्ययस्य विषयः अभवत् इदानीं नुल् प्रत्ययं स्वीकुर्मः नुल् प्रत्यय अपि कर्तृर्थे इति भवति कर्तारं सूचयति क्रियायाः कर्तारं सूचयति अत्रापि नुल् प्रत्यये नकारस्य प्रथमनकारस्य तथा अन्तिमलकारस्य लोपः भवति उ इति एव अवशिष्यते उ अस्य स्थाने युवोरनकौ इति सूत्रेण उकारस्य अक इति आदेशः भवति उकारस्य स्थाने अक इति आदेशः भवति यद्यपि उकारः अवशिष्यते उकारस्य स्थाने अक इति आदेशः भवति प्रत्ययः नुल् प्रत्यय तत्र नकारस्य प्रथमनकारस्य तथा अन्तिमलकारस्य लोपः भवति उ इति अवशिष्यते उकारस्य स्थाने अक इति आदेशः भवति अक आदेशः भवति रक्ष इति धातुः अस्ति नुल् प्रत्ययं योजयामः चेत् णकारस्य उकारस्य लकारस्य लोपः भवति उकारः एव अवशिष्यते रक्ष् प्लस् उ उकारस्य स्थाने अक इति भवति
रक्ष प्लस अक रक्षकः इति प्रातिपदिकं भवति. रक्षक इति प्रातिपदिकः लभ्यते. पुल्लिङ्गे रक्षकः रक्षिका. इका स्त्रीलिङ्गे इका इति आदेशः भवति. रक्षिका इका इति भवति. अतः रक्षिका इति भवति. रक्ष प्लस वो उकारस्य स्थाने अक इति आदेशः. रक्ष प्लस अक रक्षक इति प्रातिपदिकं. सो रक्षकः पुल्लिङ्गे, स्त्रीलिङ्गे इका इति भवति. अतः रक्षिका इति स्त्रीलिङ्गे भवति. रक्षकः रक्षिका. अत्रापि कानि परिवर्तनानि भवन्ति इति पश्यामः. उपधावर्णः, अत्र उपधावर्णः एव. अकारः उपधावर्णः अस्ति चेत् आकारः भवति, वृद्धिः भवति. इकारस्य एकारः भवति, उकारस्य ओकारः भवति, ऋकारे आर् भवति. अन्तिमवर्णः इ अस्ति चेत् ऐ भवति. अन्तिमवर्णः इतर उपरि दत्तानि उपधावर्णानि सन्ति. उदाहरणानि पश्यामः. पट् प्लस नूल् अकारः उपधावर्णः, अतः आकारः भवति. पाठ प्लस उल् उ भवति. पाठ प्लस उ पाठक. अक इति आदेशः. पाठ प्लस अक पाठक इति प्रातिपदिकः लभ्यते. पाठकः पुल्लिङ्गे, पाठिका स्त्रीलिङ्गे, पाठकम् इति नपुंसकलिङ्गे. पाठक इति प्रातिपदिकं. नश् प्लस नूल् अकार ना इति भवति. नकारस्य ना इति भवति. नाश् प्लस वु नाश् प्लस अक नाशक इति प्रातिपदिकं. नाशकः नाशिका नाशकम् इति त्रिश्लोङ्गेषु. नश् नाशकः पाठकः. केचन अपवादाः सन्ति. जन् प्लस नूल् जनकः एव जानकः इति न भवति. शं शमकः भवति. दं दमकः भवति. यं यमकः इति भवति. अन्यानि सन्ति वा अहं न जानामि. ईकारस्य नी इति अस्ति. ईकारः तस्य तत्र नै इति भवति. नै प्लस नूल् नै प्लस अक भवति. नै प्लस अक अयादिसन्धिद्वारा नायकः इति भवति. नाय प्लस अक नायक इति प्रातिपदिकः लभ्यते. नायकः नायिका नायकम्. अकारान्तधातुः अस्ति चेत् यकारः अपि भवति. अकस्य आदेशस्य पूर्वं दा प्लस य प्लस वु दाय प्लस अक दायक इति भवति. दायकः पुल्लिङ्गे. आकारान्तधातूनां विषये अस्ति. दा इति धातु. अत्र पा इति धातु. पा प्लस नूल् पायक. पायकः पुल्लिङ्गे. स्थायकः. सर्वे जानन्ति. लेखकः लेखक इति प्रातिपदिकं लेखकः इति. स्त्रीलिङ्गे लेखिका भवति. प्रातिपदिकं लेखकं. मित्रं मम मित्रं लेखकम् अस्ति. मोचक इति.
क्रीडकः क्रीडक ईकार किल अन्तिम वर्णः नास्ति उपधावर्णः अस्ति नी इति स्थाने अन्तिमवर्णः अस्ति रोधक चालक रोधक क्रायक क्रायक नायक नायकः इति अस्ति किल क्रायक छेदक भोजक त्याज त्याजक त्याजक मोचक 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 उत्तम किल पूर्वयुक्तं किल प्रातिपदिकं कायकस्य अर्थः यः पिबति सः मेजर्स वनु मेजर्स माति माति धरति ध्यायक इत्युक्ते किम् ख्यायक इत्युक्ते किम् ख्यायक इत्युक्ते किम् ख्याति यस्य ख्याति अस्ति न यः वर्णनं करोति सः इति आख्यानं करोति ख्यायक कारक कारक विभक्ति कारक आर् आर् भवति आर् भवति आर् भवति रकारकस्य आर् भवति धारकः धारक मारक स्मारक तारक मरति मारति मारति म्रियते मरति म्रियते म्रियते राजा प्रजानां पालकः धनस्य चोरः धनस्य अपहारकः तृप्रत्यये अपहर्ता इति भवति यत्र मूलप्रत्यये अपहारकः इति भवति अर्थः समानः
पुनः वदतु पुनः वदतु धनिकः सम्पदः दायकः नामिका इति नामिका नामिका इति श्रावकः गीतस्य श्रावकः तत्र श्रोता इति भवति किल तत्र श्रावकः मुष्य ओकारे भवति किल मोषकः मोषकः मूषकः न मोषकः ओदनस्य पाचकः पाचिका माता अस्ति किल पाचिका कर्षकः कर्षकः कृषकः कर्षकः परन्तु अत्र एकवारं कृषकः इति फार्मर् यः कर्षणं करोति सः प्लो वन हू प्लोस कृषेव आनन्ददायकं नृत्यम् आनन्दस्य दायकम् तद् भिन्नाः शब्दाः पदम् अस्ति इति देशरक्षिता आसीत् किल अन्य अत्र देशरक्षकः वेणु धर्मपालकः कथा लेखिका तर्जकः तर्जकः पुत्रतर्जकः दण्डकः अन्नभक्षकः मन्थकः तदि मन्थकः मन्थकः अनन्तमां मन्थकः कथं भवति? मन्थ धातु मथनाति क्रियापद मथनाति बट हियर मन्थकः
गाता गायकः या नयति नेत्री नायिका नायिका यदा किमस्ति नायिका one who takes takes forward the play अभिनेत्री या कर्त्री कर्त्री कारिका पठिता पाठक पठिता पाठकः गामकः गकारस्य आकारः भवति गामकः इति भवति गामकः पाठक पकारस्य आकारः भवति अकारस्य आकारे परिवर्तनं भवति सा अपि पाठकः तदपि पाठकः भवति सा अपि पाठकः पठति सः पाठकः सन्दर्भम् अनुसृत्य भवति इति मन्ये अहं मन्ये यः पठति सः पठिता पाठकः यः पाठयति सः अपि पाठयिता पाठकः इति पाठकः पाठयकः इति पाठयति यत् न पाठयकः एवं च नाट् श्योर् नीच् प्रत्ययः भवति इति पाठयिता पाठयकः एवं च इत्येव भवति अध्यापकः इति अर्थः नीच् वर्तते तत्र पाठकः इत्यत्र मूल्ये इत्यनेन किं भवति इति न जाने द्रष्टव्यम् अनन्तरं गात्री गायिका त्रायिका रक्षिता महिमा मंडळ महिमा दट इज फुलिंग ओनली रक्षति सः ज्ञानदायकमासीत् ज्ञानदायकः But he started that. So Tuvarkal Rashida. And it just started Rakshita. रक्षिता नियर इट इज पुल्लिङ्गस्य परन्तु पुल्लिङ्ग अत्र पुल्लिङ्ग दृश्यते रक्षिता परन्तु यः रक्षति इति रक्षिता इति किल किन्तु यः रक्षितः म्हळ्यार सा रक्षिता स्यात् तर्हि पिङ्गड प्रत्ययः द वन हू इज प्रोटेक्टेड
डायरेक्टली रक्षितः धर्मो रक्षति रक्षितः रक्षितः धर्मः रक्षति वेरी गुड सूपर